पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं स्वाहा सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं स्वाहा प्रसन्नवदनः सुखादीन स्थितिस्मितः स्वाहा दक्षिणे पार्श्वे देवीं वामे स्वधां तथा दक्षिणहस्तैस्तु शक्तिमन्नं द्विजं सुरं सोमरं विदनं वामे कृतवाचं दधारयन् मेषारूढं जटापत्रं गौरवर्णं महोजसं गोमध्वजं लोहिताक्षं सप्ताप्तिसर्वकामदम् आत्माभिमुखमासीनं देवं ध्यायेद्धतासनम् एष हि देवः परिजोऽनुगर्वा पूर्वो हि जातस्तवगर्भे अन्तः स विजायमानस्तजनिश्चमानः प्रत्यङ्मुखात् तिष्ठति विश्वतोमुखः अन्नरेलाचय हे प्राङ्मुखाग्ने मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यथोक्तैः त्वया हविर्गृहाणा नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं स्वाहा सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं स्वाहा दास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिविरूपाश्रितं स्वाहा चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रिया सुशोभितोरस्कं रत्नकेयूरमुद्रितं स्वाहा काञ्चनसङ्काशं पीतनिर्मलवाससं इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा हीराहितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं कमलसंवासं कृत्वा लुकवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः स्वाहा सर्वगोपिस्तम्भवासः हालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः स्वाहा सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः स्वाहा गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं स्वाहा दीप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं दीप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं स्वाहा क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं स्वाहा वीक्षन्तं घूर्णयन्तं
कलशतैर्दिव्यसिंहं नमामि वीक्षन्तं पूर्णयन्तं करनिकलशतैर्दिव्यसिंहं नमामि स्वाहा श्रीनरसिंह जय नरसिंह जय जय नरसिंह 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 ಅವ್ರಿಗೆ ರೆಡಿ ಜಾತಿಗೆ ಪಂಚವಾಕ್ಯ ಶ್ರದ್ಧಾಂ ಮೇಧಾಂ ಯಶಃ ಪ್ರಜ್ಞಾಂ ವಿದ್ಯಾಂ ಬುದ್ಧಿಂ ಶ್ರಿಯಂ ಬಲಂ ಆಯುಷ್ಯಂ ತೇಜಃ ಆರೋಗ್ಯಂ ದೇಹಿ ಮೇ ಅವ್ಯವಾಹನ ಶ್ರಿಯಂ ದೇಹಿ ಮೇ ಅವ್ಯವಾಹನ ఓం నమః ఇది మీ మనసులోని కోరికలు దేవుడికి చెప్పుకోండి విశ్వస్మృత్యాచనామోక్త్యాతపోహమప్రియాదిషు న్యూనం సంపూర్ణతాం యాతి సత్యో వందే తమచ్యుతం మంత్రహీనం క్రియాహీనం భక్తిహీనం హుదాశన యద్భుతంతమయా దేవా పరిపూర్ణం తదస్తుతే అనయా ధ్యానవాహనాదేశాదిత్తి లక్ష్మీ గణపతి హోమయాది భగవాన్ సర్వాత్మకః విజయ గణపతి సుప్రీణోతు లక్ష్మీ గణపతి ప్రసాద సిద్ధిరస్తు అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోయం ఇది మాం మత్వా క్షమస్వ విఘ్నేశ్వర మమ సకల అపరాధాన్ క్షమా नरसिंह